धारावाहिकं गीताप्रश्नोत्तरम् अष्टादशोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अर्जुन उवाच। हे भगवन्, सन्न्यासस्य त्यागस्य च तत्त्वं पृथक्तया ज्ञातुम् इच्छामि। कृपया उच्यताम्। श्रीकृष्ण उवाच। अर्जुन, सन्न्यासे त्यागे च दार्शनिकानां चत्वारि मतानि सन्ति। तानि अहं वदामि, शृणु। हे केशव, कानि मतानि सन्ति तानि? हे पार्थ, केचन दार्शनिकाः वदन्ति यत् काम्यकर्माणां न्यासं हि सन्न्यासं स्यादिति। केचन वदन्ति यत् सर्वकर्मणां फलत्यागः हि त्यागः स्यादिति। अन्ये केचन वदन्ति यत् कर्माणि दोषवत् त्याज्यानि एव इति। इतरे केचन मनीषिणः यज्ञदानतपोरूपाणि कर्माणि न त्याज्यानि इति वदन्ति। विदुषाम् इमानि चत्वारि मतानि मया उक्तानि। त्वया तदवगतं वा अर्जुन? आम्, दार्शनिकानां विदुषां वा चत्वारि मतानि तु मया अवगतानि एव। परन्तु अस्मिन् विषये तव मतं चेत् किम्? एतदेव श्रोतुकामोऽस्म्यहं भगवन्। हे भारत, सन्न्यासः त्यागः चेति द्वयोर्मध्ये त्वं प्रथमतः त्यागविषयकं मे मतं शृणु। यतो हि त्यागः त्रिविधः प्रोक्तः। यज्ञदानतपोरूपाणि कर्माणि न कदापि त्याज्यानि। प्रत्युत तानि अवश्यमेव कर्तव्यानि। कारणं तेषु एकमपि कर्म मनीषिणः पुनाति। भगवन्, केवलम् एतानि एव त्रिविधानि कर्माणि कर्तव्यानि सन्ति किम्? हे कुन्तिपुत्र, अन्यान्यपि सन्ति कर्माणि तु, परन्तु उपर्युक्तानि यज्ञदानतपोरूपाणि एवञ्च अन्यान्यपि शास्त्रविहितानि कर्माणि आसक्तिं फलेच्छाञ्च त्यक्त्वा मनुष्यैः कर्तव्यानि इत्येव मदीयं निश्चितम् उत्तमं च मतमस्ति। अर्जुन, भगवन्, इतः पूर्वं त्वया यत् त्रिविधत्यागस्य विषये उक्तं तस्य स्वरूपं किम्? हे भारत, नियतकर्मणां त्यागः नोचितः कस्यचित् कृते अपि। यदि मोहवशतः केनापि तानि नियतकर्माणि त्यज्यन्ते तर्हि तादृशः त्यागः तामसत्यागः उच्यते। भगवन्, राजसत्यागः चेत् कीदृक् भवति? कर्तव्यकर्मणः सम्पादने दुःखमेव इति मत्वा यदि कश्चन शारीरिकक्लेशभयात् कर्मकरणम् एव त्यजति तर्हि तादृशः त्यागः राजसत्यागः उच्यते। सात्विकत्यागः चेत् कथं स्यात् केशव? हे पार्थ, यत् नियतं कर्म तस्य सम्पादनं मनुष्यस्य कृते परमावश्यकता अस्तीति अभिज्ञाय कर्मणाम् आसक्तिं फलेच्छां च त्यक्त्वा नियतकर्म तु कर्तव्यमेव इत्येतादृशः मनसः दृढनिश्चयः सात्विकः त्यागः उच्यते। त्यागं कर्तुम् इच्छुकः मनुष्यः कीदृक् भवति भगवन्? अर्जुन, तादृशः त्यागकर्ता मनुष्यः सकामयुक्तानि निषिद्धकर्माणि तु त्यजति, परन्तु नैव द्वेषपूर्वकम्। तथैव शास्त्रविहितानि कर्माणि तु करोति, परन्तु नैव रागपूर्वकम्। इत्येतादृशः मतिमान् त्यागी मनुष्यः निस्सन्देहम् आत्मस्वरूपे तिष्ठति। केशव, एवं कुतो वा मनुष्येण रागपूर्वकं द्वेषपूर्वकं च वृथा कर्मरूपः परिश्रमः करणीयः? कर्मणां सर्वथा त्यागः एव क्रियेत चेत् किं स्यात्? न हि पार्थ, एवं न शक्यते कदाचिदपि।
देहधारी मनुष्यः कर्माणि सर्वथा त्यक्तुं न शक्नुयात्, परन्तु यः सर्वथा कर्मफलं त्यक्तुं शक्नुयात् सः हि त्यागी कथ्यते। कर्मफलम् इत्युक्ते तत् कतिविधं भवति भगवन्? भारत, कर्मफलमपि त्रिविधमेव भवति। अनुकूलं प्रतिकूलं मिश्रितं चेति त्रिविधं फलं भवति। अर्थात् इष्टम् अनिष्टं मिश्रितं चेति नामत्रयेणापि प्रोक्तमस्ति। मनुष्यजीवनकाले यदा अनुकूला परिस्थितिः आयाति तदा सः इष्टफलम् आस्वादयेत्, सुखी च भवेत्। एवं प्रतिकूलपरिस्थितिः आयाति चेत् अनिष्टफलम् अनुभवेत्, सः दुःखी च भवेत्। मिश्रितफलं नाम अनुकूलप्रतिकूलयोः परिस्थित्योः मध्यवर्ति फलं। परन्तु अत्र विशेषता यत् यदि मनुष्यः फलेच्छापूर्वकं कर्म करोति तर्हि तस्य फलं मरणानन्तरमपि भवति। परन्तु यदि फलेच्छां त्यक्त्वा कर्म तु अवश्यं कर्तव्यमेव इति भावनया करोति तर्हि तत् कर्मफलम् इह परत्र च न कुत्रापि भवति, बाधते वा। तस्य त्रिविधस्य कर्मफलस्य निष्पत्तिहेतुः कः भगवन्? भारत, कर्मान्तकरणे सांख्यशास्त्रे कर्मणां सिद्धौ पञ्चहेतवः कथिताः सन्ति, तान् मत्तः शृणु। आम्, तेषां कानि नामानि भगवन्? पार्थ, शरीररूपम् अधिष्ठानं, कर्ता, विविधं करणं, तेषां विविधाः चेष्टाः, संस्कारः चेति नामकाः पञ्चहेतवः सन्ति। मनुष्यः स्वकीयैः शरीरवाङ्मनोभिः शास्त्रविहितम् अथवा शास्त्रनिषिद्धं यदपि कार्यम् आरभते तस्य एते पञ्चहेतवः भवन्ति। भगवन्, कर्मसिद्धौ पञ्चहेतवः स्युः इति कथनस्य तात्पर्यं नावगतं मया, कृपया स्पष्टीक्रियताम्। अहो कुन्तीपुत्र, कर्माणि तु शरीरवाङ्मनोभिः हि भवन्ति नो। आत्मनि तु नैव किमपि कर्तृत्वं, परन्तु यः कर्मसु आत्मानं कर्तारं मन्यते सः मूढः तु न सम्यक् जानाति, यतोहि तस्य बुद्धिः निर्मला न भवति। प्रभो, यदि आत्मानं कर्तारं मन्यते तर्हि अत्र का विप्रतिपत्तिः? पार्थ, यस्मिन् मनुष्ये अहं करोमि इति अहङ्कारः भावः न विद्यते, यस्य च बुद्धिः कर्मफलेषु आसक्ता न भवति, सः मनुष्यः सर्वान् प्राणिनः हत्वा अपि न हन्ति, न च हननदोषात् सः निबध्यते इति सम्यक् विद्धि। तर्हि भगवन्, यदा कर्मभिः सह आत्मनः सम्बन्धः एव न स्यात् तदा कस्य प्रेरणया मनुष्यः कर्म कुर्यात्? शृणु अर्जुन, ज्ञानं ज्ञेयं परिज्ञाता च एतैस्त्रिभिः कर्मप्रेरणा भवति, तथैव करणं कर्म कर्ता च एतैस्त्रिभिः कर्मसङ्ग्रहः भवति इति जानीहि। भगवन्, कर्मप्रेरणार्थं कर्मसङ्ग्रहः त्रिविधः उक्तः त्वया, तेषां प्रधानाः भेदाः के? पार्थ, सांख्यशास्त्रे गुणानुसारेण ज्ञानस्य कर्मणः कर्तुश्च त्रिविधाः मुख्याः भेदाः प्रोक्ताः सन्ति, तान् त्वं सम्यक्तया शृणु। तर्हि भगवन्, ज्ञानस्य त्रिविधेषु भेदेषु प्रथमतः सात्विकं ज्ञानं कथमत् स्यादिति ज्ञातुमिच्छामि। आम् अर्जुन, शृणु तावत्। येन ज्ञानेन मनुष्यः विभक्तेषु सर्वप्राणिषु विभागरहिताम् एकाम्
अविनाशिनीं सत्तां पश्यति तादृशं ज्ञानं सात्विकं प्रोच्यते। राजसं ज्ञानं चेत् कीदृशं भवति भगवन्? यया दृष्ट्या मनुष्यः विभक्तेषु सर्वप्राणिषु समभावेन स्थितां सत्तां पृथक् पृथक् पश्यति तज्ज्ञानं राजसं विद्धि। तामसं ज्ञानं चेत् किं भगवन्? अस्मिन् जायमाने म्रियमाणे च शरीरे एव यज्ञानम् आसक्तम् अयुक्तिसङ्गतं तत्त्वज्ञानरहितं तुच्छं च भवति तादृशं ज्ञानं तामसं कथ्यते। आम्, त्रिविधं ज्ञानं यथामति अवगतम्। इदानीं भगवन् त्रिविधकर्मसु सात्विकं कर्म किमिति मां सम्यक् बोधय। शृणु भारत, आसक्तिरहितैः अथवा फलेच्छारहितैः मनुष्यैः यत् नियतकर्म अरागद्वेषपूर्वकम् एवं कर्तृत्वाभिमानरहितैः सद्भिः क्रियते तादृशं कर्म सात्विकम् उच्यते। राजसं कर्म चेत् कीदृशं स्यात् भगवन्? पार्थ, भोगेच्छायुक्तैः अहङ्कारयुक्तैः च मनुष्यैः परिश्रमपूर्वकं यत् कर्म क्रियते तत् राजसं कथ्यते। भगवन्, तामसं कर्म चेत् किम्? हे कुन्तिपुत्र, परिणामः, क्षतिः, हिंसा, सामर्थ्यम् इत्यादिकम् अविचार्य एव यत् कर्म प्रारभ्यते तत् तामसम् उच्यते। अस्तु भगवन्, ज्ञानकर्मणोः त्रिविधं पृथक् पृथक् स्वरूपं त्वत्तः मया श्रुतं यथामति ज्ञातं च। एवमेव त्रिविधेषु कर्तृषु सात्विकः कर्ता कीदृशः भवति? आम् अर्जुन, शृणु तावत्। यः साधकः अनासक्तः, अहङ्काररहितः, धैर्यशीलः, उत्साहयुक्तः, कर्मणां सिद्ध्यसिद्ध्योः निर्विकारः च तिष्ठति तादृशः कर्ता सात्विकः प्रोच्यते। राजसः कर्ता चेत् कः भगवन्? पार्थ, यः कर्ता रागी, कर्मफलेच्छुकः, लोभी, हिंसुकः, अशुचिः, हर्षशोकादिभिः संयुक्तः भवति सः राजसः कर्ता कथ्यते। तामसः कर्ता चेत् भगवन्? यः सावधानरहितः, कर्तव्याकर्तव्ययोः विषये शिक्षाहीनः, स्तब्धः, हठी, कृतघ्नः, आलसी, विषादी च स्यात् सः कर्ता तामसः इति विद्धि। अर्जुन, भगवन्, एतस्मात् त्रिविधभेदात् अतिरिच्य अन्येषां केषां भेदान् ज्ञातुम् आवश्यकता अस्ति? हे कुन्तिपुत्र, कर्मसङ्ग्राहककरणेषु बुद्धिः धृतिः च मुख्ये स्तः। ययोः भेदान् ज्ञातुम् अतीव आवश्यकमस्ति। अतः त्वम् इदानीं गुणानुसारेण बुद्धिधृत्योः अपि पृथक्तया त्रिधा भेदं शृणु। यद्विषये चाहं सुस्पष्टं त्वां श्रावयिष्यामि। अर्जुन, या बुद्धिः प्रवृत्तिं निवृत्तिं च कर्तव्यम् अकर्तव्यं च भयम् अभयं च बन्धं मोक्षं च यथावत् जानाति सा बुद्धिः सात्विकी उच्यते। राजसी बुद्धिः चेत् का केशव? हे धनञ्जय, या बुद्धिः धर्मः अधर्मः कर्तव्यम् अकर्तव्यम् इत्यादीन् विषयान् यथावत् न जानाति सा राजसी कथ्यते। तामसी बुद्धिः चेत् भगवन्? अहो पृथानन्दन,
अज्ञानान्धकारेण आवृता या बुद्धिः सा धर्मम् एव अधर्मं तथा अधर्मं च धर्मं मन्यते। एवमेव सा सर्वान् अपि विषयान् विपरीतान् मन्यते। एतादृशी बुद्धिः तामसी स्यादिति जानीहि। भगवन्, इतः पूर्वं त्वया त्रिविधा भक्तिविषयिणी वार्ता कथिता। इदानीं धृतिविषयिणी त्रिविधां वार्तामपि श्रोतुमिच्छामि। तर्हि सात्विकी धृतिः कीदृशी भवति केशव? अस्तु पार्थ, शृणु। यया समतोपेतया अव्यभिचारिण्या धृत्या अर्थात् धारणशक्त्या मनुष्यः मनःप्राणेन्द्रियक्रियाणां धारणं करोति सा धृतिः सात्विकी उच्यते। राजसी धृतिः चेत् का भगवन्? हे अर्जुन, फलकामी मनुष्यः यया धृत्या धर्मकामार्थान् आसक्तिपूर्वकं धारयते तादृशी धृतिः राजसी स्यात्। तामसी धृतिः चेत् कथं स्यात् भगवन्? हे भारत, दुष्टमतिः मनुष्यः यया धृत्या निद्रां भयं शोकं विषादं दर्पं च न त्यजते सा धृतिः तामसी कथ्यते। तामसः मनुष्यः निद्राभयादिकं किमर्थं न त्यजति भगवन्? सुखप्राप्तेः लालसया हि सः तस्मात् न विमुञ्चति। तत् सुखं किं भगवन्? हे पार्थ, तस्य सुखस्य अपि त्रिविधः भेदः भवति। तेषु त्रिविधेषु सुखेषु सात्विकं सुखं प्रथमतः मत्तः शृणु। यस्मिन् सुखे साधकः मनुष्यः भजनं ध्यानं सेवा इत्यादिषु साधनाभ्यासेषु रमणं करोति, यस्माच्च दुःखानाम् अन्तः भवति। अन्यच्च यत् सुखम् आरम्भकाले विषवत् क्लेशदायकं प्रतीयते चेदपि परिणामे तदेव अमृततुल्यं सुखकरं भवति। अतः एव तत् परमात्मसम्बद्धायाः बुद्धेः प्रसादात् सञ्जातं तादृशं सुखं सात्विकं प्रोच्यते। राजसं सुखं चेत् किं भगवन्? यत् सुखं विषयेन्द्रियसंयोगात् उद्भवति, यच्च आरम्भे अमृतवत् भासते परन्तु परिणामे विषवत् क्लेशकरं सञ्जायते, तादृशं सुखं राजसम् आख्यायते। भगवन्, तामसं सुखं चेत्? अर्जुन, निद्रा आलस्यं प्रमादः इत्यादिभ्यः समुत्पन्नं यत् सुखम् आरम्भे परिणामे च उभयथा मोहकारकं भवति तत् तामसं सुखं प्रकीर्तितम्। भगवन्, एवं त्रिधा भेदाः इतरेषां केषां भवन्ति? पृथिव्यां स्वर्गे देवेषु च अन्यत्र च कुत्रापि एतादृशं वस्तु नास्ति यत् तत् प्रकृतिजन्यैः त्रिभिर्गुणैः रहितं स्यात्। अर्थात् समस्ता त्रिलोकी एव त्रिगुणात्मिका वर्तते।